गणाधीशाय नमः। अस्य श्रीराम रक्षा स्तोत्र मंत्रस्य बुधकौशिकर्षिः अनुष्टुप्यन्दः श्री सीतारामचंद्रो देवता सीता शक्तिः श्रीमद्हनुमान् कीलकम् श्रीराम रक्षा स्तोत्र जपे विनियोगः ध्याये राजानुभावम् दशशरदर्शम् बद्धपद्मासनस्थम् पीठं वासोसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढा सीतामुखकमलविललोचनम् नीरधामम् नानालङ्कारदीप्तम् दत्तमरुजटामण्डलम् रामचन्द्रम् चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् पुंसामापातकनाशनम् ध्यात्वा नीलोत्पलश्याम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटामुकुटमण्डितम् सासीतोणधनुर्बाणपाणिम् नक्तम् चरान्तकम् स्वलीलया जगत्पातुमाविर्भूतमजम् विभवम् रामरक्षा पडे पापग्निम् सर्वकामदाम् शिरो मे राघवः पातु बालं दशरथात्मजाम् कौसल्ययो दशो पातु विश्वामित्रप्रियसुते गाढम् पातु मखत्रातामुखम् सौमित्रिवत्सला जिह्वा विद्यानिधि पातु कण्ठम् भरतवन्दिता स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुका करौ सीतापतिः पातु हृदयम् जामुदकृते मध्यम् पातु करद्धम् नाभीम् जाम्बवदाशयम् सुग्रीवेशकरी पातु शक्तिनी हनुमत्प्रभो पूर्वरघुत्तमः पातु रक्षः कुलविनाशकः जानुनी सेतुगत् पातु जङ्गे दशमुखान्तकः पादौ विभीषणः श्रीदः पातु रामोऽखिलमपो एताम् रामबलोपेताम् रक्षामि सुकृतिवडे विजयी विनी भवेत् पाताल भूतल व्योमचारिण छत्रचारिण न दृष्टमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनामाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्था सर्वसिद्ध्याम् वज्रपञ्जरनामेदं यो रामकवचस्मरे अव्याहतः सर्वत्र लभते जयमङ्गलम् आदिष्टवान्यथा स्वप्ने राम रक्षामि मामर तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिका आरामः कल्पवक्षाणाम् विरामः सकलापदाम् अविरामस्य लोकानाम् रामः श्रीमान् सनप्रभो तरुणौ रूपसम्पन्नः सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनश्वतां रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमः आत्मसज्जधनसा विशुद्धृषा वक्षया सुगनसङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणावकृत पति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो इव गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दशरथी शूरो लक्ष्मणानुचरो वै काकुत्स्थः पुरुषः पूर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वाधरः श्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्येन ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम
श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र शरणं मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गणामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयाळु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखं वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणि सदा विजेते रामं रमेशं भजे रामेणाव्ययता निशाचरमो रामाय तस्मै नमः रामन्नास्ति परायणं परतं रामस्य दासोऽस्म्यहं रामे चित्ताय सदा भवतु मे भो राममामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं श्रीराम नाम वरानने इति श्रीबुधकौशिकर्षिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु। जय श्री रामचंद्र भगवान की जय श्री वीरमारुति देव की जय श्री बुधकौशिक ऋषि की जय श्री स्वामी जी महाराज जी की जय श्री सर्वदेव देवी स्वरूपों की जय।